ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 24तमः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ वयं मघवाबहुलम् इति सूत्रगतं विचारं कृतवन्तः। तत्र श्वन्नुक्षन् इति निपातनात् मघशब्दात् मतुपाच्च भाषायामपि शब्दद्वयसिद्धिम् आश्रित्य एतत् सूत्रम् आकरे प्रत्याख्यातम्। आकरे नाम केशाद्वोन्यतरस्याम् इति सूत्रे कैयटग्रन्थः भवति, तत्र अस्य प्रत्याख्यानं कृतं वर्तते इति। तत्र कैयटस्य के विचाराः सन्ति ते विचाराः अस्माभिः तत्र व्याख्यायां पठिताः। तदनन्तरं तत्र नाम लोकेऽपि प्रयुक्तः अयं प्रयोगः शिष्टसम्मत एव वर्तते इति भट्टिकाव्यस्य एकम् उदाहरणं तत्र मूले एव ग्रन्थकारेण प्रदत्तं। तत्र नाम तस्य भट्टिकाव्यस्य प्रयोगः एव कश्चन अस्माभिः लक्षितः। तत्र हविर्जक्षिति निश्शङ्को मखेषु मघवानसौ इति अस्माभिः तत्र पठितं। तत्र मघवान् इति प्रयोगः कृतः दृश्यते। तदनन्तरं मघवन्तौ मघवन्तः, हे मघवन् हे मघवन्तं मघवन्तौ मघवतः मघवता मघवद्भ्याम् इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः सर्वेषु वचनेषु सर्वासु च विभक्तिषु साधितानि। ततः एतावन्ति रूपाणि तु अस्माभिः तत्र त्रित्वपक्षे साधितानि। त्रित्वाभावपक्षे तावत् मघवा मघवानो मघवानः मघवानं मघवानो इति इमानि रूपाणि सुटिपरतः राजशब्दवदेव भवन्ति इति तत्र उक्तम्। ततः तत्र शसादौ परतः कश्चन विशेषः अस्माभिः पठितुम् आरब्धः। स च विशेषः श्वैव मघो नाम तद्धिते इदञ्च सूत्रम् अस्माभिः पठ्यमानमेव वर्तते। तत्र सूत्रस्य अर्थः अस्माभिः दृष्टः। अन्नन्तानां भसंज्ञकानाम् येषां केषां श्वन् युवन् मघवन् इत्येतेषाम् अतद्धिते परे नाम तद्धितभिन्नः प्रत्ययः यदा परतः भवति तदा सम्प्रसारणं स्यात् नाम सम्प्रसारणं भवति इति तत्र अस्माभिः पठितम्। ततः तत्र द्वितीयाविभक्तेः बहुवचने शूनः इति प्रयोगः अस्माभिः साधनीयः वर्तते। तत्र विमर्शः प्रचलति। तत्र तदेव नाम अस्माभिः वस्तुतः तस्य रूपस्य सिद्धिः कृता एव। क्षन्तव्यः, शूनः तु अग्रे आगमिष्यति। मघवन् मघोनः इति रूपं साधितं शूनः तु साधयिष्यते। तस्य तु गतपाठे चर्चा एव एतावता न जाता वर्तते। अस्तु, तर्हि तदेव सम्प्रसारणं कृतं। मघवन् इत्यत्र वकारस्य उकारः इति जातः। वकारोत्तरवर्ती अकारस्तु तत्र तथैव स्थितः। तस्य सम्प्रसारणाच्च इत्यनेन पूर्वरूपं विहितं। मघ उ न इति जाते ततः तत्र गुणः कृतः। मघो न अस् मघो नस् अस् अर्थात् शस् इत्यस्य अस् सः अवशिष्टः भवति तत्र। अतः मघो नस् सस्य ऋत्वे विसर्गे सति मघोनः इति रूपं तत्र अस्माभिः साधितम्।
समीचीनं। ततः तत्र अग्रे व्याख्यायाः नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। वस्तुतः तत्र विचारः प्रचलति, अनन्तानाम् इति कुतः उक्तम् इति। तत्र उक्तं व्याख्यात्र श्वयुवमघोनाम् अन्नन्तत्व अव्यभिचारात्, नाम अन्नन्तत्वे तत्र या कापि समस्या एव नास्ति, ते तु अन्नन्ताः एव सन्ति। पुनरपि अन्नन्तविशेषणं कुतः देयं? किम् अन्नन्तभिन्नाः अपि एते भवन्ति वा? तदेव किमर्थम् अन्नन्तत्वविशेषणं कथयति? मघवन् शब्दे नकारस्य त्रादेशपक्षे अपि, नाम यत् अन्नन्तं नास्ति इति भवतः भाति अथवा भासते, त्रादेशपक्षे नाम तृ इति आदेशः यस्मिन् पक्षे क्रियते तस्मिन् पक्षे, त्रादेशपक्षे अपि एकदेशविकृतस्य अनन्यतया, नाम त्रादेशः कृतश्चेदपि एकदेशविकृतम् अनन्यवत्, एवं खलु? अनन्यतया अन्नन्तत्वसत्त्वात् इति प्रश्नः, एवं खलु? नाम अन्नन्तत्वं तस्य तिष्ठत्येव एकदेशन्यायं पुरस्कृत्य, अतः कुतः अन्नन्ता इति विशेषणं दीयते? तदनन्तरम् अस्माभिः तत्र पठिता पङ्क्तिः अग्रे, मघवतः मघवता इति मूले दत्तं खलु? कथयति? त्रादेशपक्षे मघवन् शब्दे सम्प्रसारणनिवृत्त्यर्थम् अन्नन्तविशेषणं, नाम अस्य प्रयोजनमेव इदं भवति अन्नन्ततया कथनस्य। त्रादेशपक्षे तत्र सम्प्रसारणं न भवतु, त्रादेशपक्षे सम्प्रसारणं न अपेक्षितं, यद्यपि अङ्गीकुर्मः वयम् एकदेशविकृतम् अनन्यवत्, एकदेशविकृतं न अन्यवत् इति यद्यपि वयम् अङ्गीकुर्मः, तथापि प्रकृते तत्र त्रादेशः यस्मिन् पक्षे तस्मिन् पक्षे सम्प्रसारणं नेष्टं, सम्प्रसारणं त्रादेशाभावपक्षे एव अपेक्षितं। मघवन् इति स्वरूपं च शब्दस्य त्रादेशाभावपक्षे एव भवति, तत्रैव सम्प्रसारणम् अपेक्षितं, त्रादेशपक्षे तु सम्प्रसारणं नापेक्षितं, तदर्थम् अन्नन्तविशेषणम्। अतः त्रादेशपक्षे तत्र मघोनः इति रूपं न भवति, द्वितीयविभक्तेः बहुवचने मघवतः इत्येव भवति, यच्च अस्माभिः पूर्वं साधितम्। एवमेव मघोना इति तृतीयाविभक्तेः एकवचने न भवति, परन्तु मघवता इत्येव रूपं भवति इति एतावान् भागः अस्माभिः गते पाठे चर्चितः। अयञ्च अस्माकं क्रमे हलन्तपुंलिङ्गप्रकरणस्य 24तमः पाठः प्रवृत्तः। अधुना तावत् हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 25तमः पाठः अग्रे आरब्धो भवति। समीचीनं। 25तमे पाठे अस्मिन् अग्रिमां पङ्क्तिं व्याख्यातुः अनुसरामः। कथयति? यद्यपि एकदेशविकृतस्य अनन्यतया अन्नन्तत्वम् अस्त्येव, नाम तदेव गतविचारः यः अस्माभिः कृतः अथवा आरब्धः अथवा अन्नन्तत्वस्य कथनस्य अपेक्षा या अस्माभिः प्रतिपादिता। यद्यपि एकदेशविकृतस्य अनन्यतया अन्नन्तत्वम् अस्त्येव, नाम अन्नन्तत्वं तत्र वर्तते एव, तथापि विशेषणसामर्थ्यात्, नाम अन्नन्तम् इति विशेषणं प्रदत्तं सर्वस्मै अपि सूत्रे परिगणिताय शब्दाय अथवा शब्दस्वरूपाय, श्वन् युवन् मघो मघवन्, कथयति? तथापि विशेषणसामर्थ्यात् श्रूयमाण नकारान्तस्य एव सम्प्रसारणम् इत्याहुः, नाम
श्रूयमाणः यः नकारान्तः नाम नकारान्तता यस्मिन् पक्षे श्रूयमाणा वर्तते सा च नकारान्तता त्रादेशाभावपक्षे एव श्रूयते वा न वा? एवं किल? तस्मिन्नेव पक्षे तत्र सम्प्रसारणमपेक्षितम्। श्रूयमाण नकारान्तस्य एव सम्प्रसारणम् इत्याहुः इति कथयन्ति अभियुक्ताः इति। मम पुस्तके अत्र पादटिप्पण्यां कश्चन विचारः सम्पादकेन लिखितः वर्तते। यदि भवतां सविधेऽपि मोतिलाल् बनारसिदास् इति प्रकाशनम् अस्ति तर्हि तत्र द्रष्टुं शक्यते। किं कथयति सः? यद्यपि व्याख्यायाः विषयः न सः, तथापि पश्यामः किं कथयति। वस्तुतस्तु एकदेशविकृतन्यायस्य लोकव्यवहारमूलतया नाम लोके व्यवह्रियते सः न्यायः। लोके यथा छिन्नपुच्छेषु स्वव्यवहारसत्त्वे अपि पुच्छवत्वव्यवहारो न जायते, तथा तान्तमघवच्छब्दे मघवन् शब्दत्वव्यवहारसम्भवे अपि नान्तत्वव्यवहारासम्भवः एव बोध्यः। अत्र विशेषः नास्ति। तत्तु अन्नन्तविशेषणद्वारा एतावद्विवरणापेक्षया सरलतया विषयः ज्ञातो भवति। अन्यथा एतावतः वचनस्य कथनाय गौरवम् अपि भवेत्। अपि च तत्र एकदेशविकृतमनन्यवत् इत्यत्रापि भ्रमजनकता स्यात्। यद्यपि सम्पादकः अपि सम्यगेव कथयन् अस्ति, अहं तत्र नाक्षिपामि, परन्तु सः अतिरिक्तः प्रयत्नः इति मम भाति। अस्तु, मूले तु समन्वयनं सम्यगेव प्रदत्तं वर्तते, परन्तु अस्तु, सर्वेषामपि स्वस्वतर्कः भवितुमर्हति, तत्र क्लेशो नास्ति। अस्तु, भवन्तः तत्र अवधानं न कृत्वा मूले एव तत्र बुद्धिं कुर्वन्तु। यदि शक्यते उभयत्रपि विचारं कृत्वा स्पष्टीकरणाय तर्हि नूनं कर्तव्यं, चिन्ता नास्ति। यावत् शक्यं वा बुद्धेः विचारपरिधेः विस्तारः कर्तव्यः। अस्तु, एवं ततः एतावता अस्माभिः त्रादेशपक्षे विभक्तिद्वयं साधितं वर्तते। मघवा मघवानो मघवानः, हे मघवन् हे मघवानो हे मघवानः। द्वितीया मघवानम् एवं मघवानं न सत्यं मघवानं मघवानौ बहुवचने तत्र अस्माभिः सम्प्रसारणं दृष्टं। मघोनः तृतीयाविभक्तेः एकवचनस्य रूपं तु तत्र अनुपदमेव अग्रे वक्ष्यते मूले। ततः पूर्वं केचन विचाराः सन्ति। कथयति व्याख्याता स्त्रियां मघवतीति। स्त्रीलिङ्गे तत्र मघवती इति रूपं भवति। कथयति मघवतः स्त्री मघवती इति रूपं भवति। कथयति पुंयोगेन स्त्रियां वृत्तौ, नाम स्त्रियां यदा वृत्तिः विवक्षिता भवति अथवा स्त्रीलिङ्गत्वेन अयं मघवत् शब्दः विवक्षितो भवति। स्त्रियां वृत्तौ उगितश्च इति ङीप्, एवं खलु, उगितश्च इत्यनेन ङीप् प्रत्ययः भवति। कथयति अत्रापि अन्नन्तत्वविशेषणात् न सम्प्रसारणम् इति भावः। एवं खलु, अन्नन्तत्वविशेषणसामर्थ्यात् तत्र सम्प्रसारणं न भवति इति। कथयति अत्र उगितचां सर्वनामस्थाने इति नुं तु न, नाम अत्र नुं न भवति। ङीपाव्यवधानेन, नाम मध्ये ङीपाव्यवधानं कृतं भवति। तान्तस्य उगितः सर्वनामस्थानपरकत्वाभावात्। एवं खलु, नाम तान्त
शब्दः यः वर्तते उगित्, तस्य सर्वनामस्थानपरकत्वाभावः, तस्मात् सर्वनामस्थानपरकत्वं न भवति, परतः मध्ये ङीपा व्यवधानं कृतं भवति, अतः तत्र नुं न प्रवर्तते। उगितिचां सर्वनामस्थाने इत्यनेन इत्यादिना नुं न तत्र न प्रवर्तते इति भावः। अग्रे कथयति, लिङ्गविशिष्टपरिभाषा तु नेह प्रवर्तते। तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति कथयामः खलु, सा परिभाषा अत्र न प्रवर्तते। कुतः? विभक्तौ लिङ्गविशिष्टाग्रहणम् इत्युक्तेरिति भावः। नाम तत्र विभक्तौ परतः लिङ्गविशिष्टाग्रहणं, नाम तदेव तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा नैव प्रवर्तते। अतः प्रकृते तत्र नुं न प्रवर्तते, किञ्च सम्प्रसारणमपि न भवति इति। परन्तु अत्र एका जिज्ञासा मम उत्पन्ना अस्ति। का? तन्नाम स्त्रियाम् इति रूपं यदुच्यमानं वर्तते मघवती इति प्रथमाविभक्तेः एकवचने, तद्रूपं त्रादेशपक्षे वा त्रादेशाभावपक्षे वा? कनिन् प्रत्ययान्तस्तु शब्दः भवति मघवन्, अर्थात् मूलतः अयं शब्दः नकारान्तः वा न वा? त्रादेशपक्षे एव मघवत् इति शब्दः लभ्यते, तत्रैव च उगितत्वम् अस्य वर्तते। एवं किल? अतः मघवत् इति यः शब्दः वर्तते, मघशब्दात् मतुपः प्रसङ्गो वा भवतु, मघवन् इति नकारान्तः यः शब्दः वर्तते, तस्य त्रादेशपक्षीया चर्चा वा भवतु, उभयत्रापि मघवती इति रूपं भवति। यथा बुद्धिमान् बुद्धिमती, नकारान्तः तु यदि शब्दः स्यात् तर्हि तु मघवती इति रूपं न स्यात्, तर्हि तु नान्तलक्षणः ङीप् तत्र प्रवर्तेत वा न वा? यथा दण्डिन् इति नकारान्तशब्दः स्त्रीत्वविवक्षायां नान्तलक्षणङीपि तत्र ङीपि सति दण्डिनी इति रूपं सिद्ध्यति, स्वामिन् स्वामिनी इत्यादिवत्। तर्हि मघवन् इति स्यात्, यदि मघवन् इति शब्दः स्वीकृतः स्यात् यदि, तर्हि तु तत्र नान्तलक्षणङीपा भूयेत, किञ्च मघवनी इति रूपं च स्यात् वा न वा? परन्तु अपि च नायं विषयः मूले उक्तः, न च अयं कथयन्नस्ति। आम्, तत्र कथयति मघवतः स्त्री मघवती, ततः एव ग्राह्यम् अस्माभिः वस्तुतः यत् प्रकृते तकारान्तः एव शब्दः एषः स्वीकृतः वर्तते। अत एव अग्रे किम् उगितश्च इति ङीप्, उगिदन्तत्वं कदा आयाति? उगिदन्तत्वं तु तदैव आयाति यदा अस्य त्रादेशः क्रियते अथवा मतुप्रत्ययः तत्र क्रियते। द्विधा रूपसिद्धिः दर्शिता किल? मतुप्रत्ययपक्षे वा उगिदत्वम् आयाति, अथवा मघवा बहुलम् इत्यनेन त्रादेशः यस्मिन् पक्षे क्रियते तस्मिन् पक्षे वा उगिदन्तत्वं तत्र लब्धं भवति। एवं हि खलु? तर्हि तथा चेत् प्रकृते एते विचाराः अत्र बुद्धौ स्थापनीयाः। वस्तुतः तत्र मध्ये स्त्रीत्वपक्षीयं रूपम् आनेय अत्र कथनाय स्वारस्यं विशेषतः अत्र चिन्तनीयं, तदपि चिन्तनीयम्। आम्, सूत्रे दलप्रयोजनसम्बद्धं यदि किमपि वर्तते तत्तु अङ्गीकुर्मः।
तदेव अत्र उक्तं खलु लिङ्गविशिष्टपरिभाषा तु नेह प्रवर्तते नाम पूर्वमुक्तं खलु अत्र उग्दिजामिति नुं तु न ङीपा व्यवधानेन तान्तस्य उगितः सर्वनामस्थानपरकत्वाभावात्। प्रायः एषा या पङ्क्तिः अस्ति नाम इतः अग्रे किं लिङ्गविशिष्टपरिभाषा तु नेह प्रवर्तते विभक्तौ लिङ्गविशिष्टा ग्रहणमित्युक्तेरिति भावः। नाम विभक्तौ परतः तस्याः नाम तदेव प्रातिपदिकग्रहणलिङ्गविशिष्टस्यापि ग्रहणम् इति या उक्तिः वर्तते सा उक्तिः न प्रवर्तते इति भावः। तेन किं तेन नाम प्रकृते इदानीं पश्यन्तु त्रादेशस्य कृते निमित्तं किम् आसीत् मघवा बहुलं मघवन् शब्दस्य वा तृ इत्यन्तादेशः स्यात् एवं खलु तत्र तु निमित्तं विभक्तिपरकत्वेन निमित्तं किमपि नास्ति खलु नाम विभक्तिपरकत्वं किमपि नास्ति खलु नाम त्रादेशस्तु कथञ्चित् भवत्येव तर्हि एषा या परिभाषा उक्ता वर्तते लिङ्गविशिष्टपरिभाषा तु अत्र न प्रवर्तते नाम स्त्रीलिङ्गे अपि नुमागमः भवतु इति तन्न अत्र प्रवर्तते तदर्थम् एषा पङ्क्तिः उच्यमाना वर्तते त्रादेशस्तु भवत्येव नाम विभक्तौ परतः लिङ्गविशिष्टाग्रहणम् इत्युक्तेरिति भावः सम्यक् अतः स्त्रियां मघवती इति रूपं यत् साधितं वर्तते तद्रूपं प्रायः त्रादेशपक्षीयम् अथवा तदेव मतुप्रत्ययान्तस्य मघवत् इति शब्दस्य तत्र अस्माभिः अवगन्तव्यं तत्त्वबोधिनीकारः किमपि कथयति वा पश्यामः स्त्रियां मघवती इति मघवती मघवत्यो मघवत्यः इति लिङ्गविशिष्टपरिभाषया उग्दिजामिति नुं न शङ्क्यः विभक्तौ लिङ्गविशिष्टाग्रहणादित्याहुः अस्तु तत्तु अस्माभिः स्फुटीकृतमेव परन्तु तदेव न त्रादेशः यस्मिन् पक्षे न जातः यत्र मघवन् इत्येव शब्दः वर्तते किं तत्रापि स्त्रियां रूपं भवेत् वा भवति चेत् तर्हि नान्तलक्षणङीपा तत्र भूयेत एवं खलु अथवा तदेव मघवन् अन्नन्तात् कश्चन तत्र निषेधः अस्ति वा स्त्रीप्रत्ययप्रकरणे इति वा तत्र द्रष्टव्यं यद्यपि तत्र मनः इति उच्यते अनश्च बहुव्रीहेः इति किमपि अग्रे निषेधः अपि वक्ष्यन्ते अस्माभिः नाम मन्नन्ताद् वा अन्नन्ताद् वा डाबुभाभ्याम् अन्यतरस्यां वा इत्येते निषेधः अग्रे स्त्रीप्रत्यये पठिष्यन्ते अतः तत्र नान्तात् कीदृशी व्यवस्था अस्माभिः ज्ञेया इति वयं नाम नान्तात् तत्र ङीपा भाव्यं वा न वा अथवा सीमा सीमे सीमाः सीमा सीमानो सीमानः इति वदेव अत्रापि रूपाणि भविष्यन्ति यथा स्त्रियां सीमन् इत्यादीनां शब्दानां भवन्ति इति प्रायः तथैव स्यात् अतः तदर्थं स्त्रीप्रत्ययप्रकरणे नान्तेभ्यः क्व निषेधः वर्तन्ते ङीवादिनां क्व च विधानं वर्तते इति सर्वम् अस्माभिः तत्र गत्वा एकवारम् अवलोकनीयम् अथवा पठिष्यते तावता अत्र यद्मूले उक्तं यद्रूपम् उक्तं मघवती स्त्रियां तद्रूपं भवति इति उक्त्वा वयम् अग्रे गच्छामः अथवा इति पठित्वा एव वयम् अग्रे गच्छामः अग्रे व्याख्याता इङ्गितं करोति अग्रिमं प्रत्युदाहरणं प्रति माघवनम् इति कथयति मूले पृष्टं तत्र किम् अतद्धिते किं माघवनं तत्र श्वयुवमघो नाम तद्धिते इति खलु उक्तं श्वयुवमघो नाम अतद्धिते इत्युक्तं नाम न तद्धिते नाम तद्धितेषु एषा व्यवस्था न भवति एवं खलु तस्य एव उदाहरणं दीयते माघवनम् इति तद्धितान्तम् उदाहरणं वर्तते कथयति पश्यन्तु सास्य देवता इति मघवन् शब्दात् अणि आदिवृद्धिः नाम सास्य देवता इति कश्चन अर्थः विशिष्टः अस्माभिः
तद्धितेषु अग्रे पठिष्यते शैशिकेषु। सा अस्य देवता, इन्द्रम् अस्य देवता इति ऐन्द्रं हविः, नाम इदं हविः ऐन्द्रं वर्तते। कुतः? यतोहि इन्द्रः अस्य देवता वर्तते, अस्य हविषः अथवा अस्य हविः पदार्थस्य। समीचीनम्। कथयति अत्र, अत्र तदेव मघवन् शब्दः मूलतः भवति। अत्र वस्तुतः सा अस्य देवता इत्युक्त्वा कथं विग्रहः कर्तव्यः? मघवा देवता अस्य इति माघवनं हविः अथवा यत्किमपि, यस्य देवता मघवा अस्ति। कथयति अत्र अणः तद्धितत्वात्, नाम अत्र माघवनमिति कथं सिद्ध्यति? मघवन् अण आदिवृद्धिः तद्धितेष्वचामादेः इत्यनेन, अर्थात् मकारोत्तरवर्ती यः अकारः अस्ति तस्य स्थाने आकारः आगच्छति। माघवन् मेलनेन माघवन सुप्रत्ययः अं पूर्वरूपं च भवति, माघवनम् इति सिद्ध्यति। कथयति अत्र अणः तद्धितत्वात्, नाम अणप्रत्ययः अत्र तद्धितप्रत्ययः वर्तते। तस्मिन् परे, नाम तादृशतद्धितप्रत्ययः यदा परतः भवति न सम्प्रसारणं, नाम सम्प्रसारणं न भवति। अन्यथा तद्धितप्रत्यये परतः भसंज्ञा किम् अस्य नास्ति इति चेत् नूनमेव अस्ति एव खलु। तर्हि अतद्धिते इति निषेधः यदि नोक्तः स्यात् तर्हि प्रकृते अपि तत्र अनिष्टं सम्प्रसारणं भवति स्म। माघोनः इति किमपि अनिष्टं रूपम् अस्माकं पुरतः तद्धितान्तं लभ्यते स्म, यत्तु नापेक्षितं। माघवनम् इत्येव रूपं तत्र अपेक्षितं भवति। एवं खलु। ततः इति मध्यविचारद्वयं कृतम्। इदानीम् अग्रे, नाम अस्माभिः मघवन् इति शब्दस्य द्वितीयाविभक्तेः तत्र द्विवचनं यावदेव, द्वितीयाविभक्तेः बहुवचनं यावदेव, अर्थात् द्वितीयाविभक्तिं यावदेव रूपाणि तत्र अस्माभिः दृष्टानि। तृतीयाविभक्तेः एकवचनस्य रूपं कथयति तत्र मघोन इति, नाम तदेव मघवन् टा सम्प्रसारणं भवति, पूर्वरूपं भवति, गुणः भवति, मघोन् आ मेलनेन मघोन इति रूपं तृतीयाविभक्तेः एकवचने सम्भवति। अग्रे मघवभ्याम् इति अग्रिमं रूपं वर्तते मूले। तत्र तदेव मघवन् इति शब्दः भवति, भ्यां प्रत्ययः परतः भवति। व्याख्याता कथयति भ्यामादौ हलि नलोपः इति भावः, नाम हलि परतः, नाम भ्यामादयः हलादयः विभक्तयः यदा परतः भवन्ति तदा तद्धितेष्वचाम क्षन्तव्यः, किं तद् स्वादिष्व सर्वनामस्थाने इत्यनेन तत्र पदसंज्ञायाः सम्प्राप्तिः भवति। पदसंज्ञा यदि लब्धा भवति तर्हि नलोपः प्रातिपदिकान्तस्य इति तत्र प्रवर्तते। तस्य कृते प्रातिपदिकत्वमपि अपेक्षितं भवति, पदसंज्ञा अपि अपेक्षिता भवति। पदसंज्ञायाः अपेक्षायां सत्यां तत्र नकारस्य लोपः भवति, अतः मघवभ्यां राजभ्याम् इतिवत् रूपं भवति इति भावः। एवं खलु मूले उक्तम् इत्यादि इति, एवं रीत्या अन्यानि अपि रूपाणि अत्र अवगन्तव्यानि। समीचीनं। तत्र द्विवचनस्य रूपं साधितम् अस्माभिः तृतीयायां मघवद्भ्यां, बहुवचने मघवद्भिः इति। पुनः चतुर्थीविभक्तेः एकवचने किं रूपं भवति इति अग्रे उक्तं पश्यन्तु। मघोने इत्यस्ति। अत्रापि सम्प्रसारणं भविष्यति। सम्प्रसारणे सति
तदेव ङे प्रत्ययः परतः वर्तते, अतः भत्तुन् लभ्यते, अतः सम्प्रसारणं भवति। सम्प्रसारणे सति मघोन्, सम्प्रसारणे मघोन् इति प्रकृतिः सर्वत्र लप्स्यते, यत्र यत्रापि सम्प्रसारणस्य अवसरः वर्तते। प्रत्ययः एव तत्र योजनीयः, तावदेव। एवं खलु? अतः मघोनि इति रूपं तत्र लभ्यते। क्षन्तव्यं, मघोने इति रूपं लभ्यते, द्विवचने मघवद्भ्यां, बहुवचने मघवद्भिः। तत्र चतुर्थी विभक्तेः एकवचनस्य चतुर्थी विभक्तेः इमानि रूपाणि साधितानि, पञ्चमी विभक्तेः एकवचनस्य रूपम् अग्रे उक्तं वर्तते, मघोनः इति। तत्र मघोनः इत्यत्र तदेव सम्प्रसारणं भवति अस्प्रत्यय, यथा द्वितीया बहुवचने रूपं साधितं तद्वदेव अत्र प्रत्ययभेदः एव, तावदेव। वस्तुतः अनुबन्धविनिर्मुक्तस्य तु प्रत्ययस्वरूपे अपि भेदः नास्ति, प्रत्ययस्थानभेदः वर्तते, तावदेव, विभक्तिभेदात् वचनभेदाच्च। द्विवचने, पञ्चमी द्विवचने मघवद्भ्यां, बहुवचने मघवद्भिः, नैव मघवद्भ्याम् इति न, मघवभ्याम् इत्येव। इतः पूर्वमपि तत्र मूले मघवभ्यां, बहुवचने मघवभ्यः, एवं मघवद्भिः मया उक्तं खलु, न सः असाधुः, मघवभिः इत्येव, यथा राजभिः इति भवति तद्वत् इति पञ्चमी। षष्ठीविभक्तेः एकवचने मघोनः इत्येव, द्विवचने ओस् परतः भवति, अतः निमित्तं लभ्यते, अर्थात् भत्तुं लभ्यते, अतः सम्प्रसारणादिकं भवति, अतः तत्र मघोनोः इति रूपं भवति षष्ठीद्विवचने। षष्ठीबहुवचने मघोना, यतोहि आम् प्रत्ययः परतः वर्तते, अतः भत्वे सति सम्प्रसारणादिकं भवत्येव, मघोना। सप्तमी विभक्तेः एकवचने मघोनि इति रूपं भवति, एवं खलु? अतः मघोनि इति तत्र सिद्ध्यति, वा न वा? इति द्विवचने मघोनोः इति इत्येव, बहुवचने राजसु इतिवत् मघवसु इति रूपं च तत्र भवति। समीचीनम्। इति मघवन् शब्दस्य तत्र त्रादेशाभावपक्षे के विशेषाः भवितुमर्हन्ति इति तेषां विशेषाणां विषये अत्र अस्माभिः श्रुतम्। सम्यक्। इदानीं तत्र अस्मिन् सूत्रे यावन्तः शब्दाः वर्तन्ते, कस्मिन्? श्वयुः मघोनाम् इत्यादि सूत्रे, तेषां शब्दानां विषये अपि अग्रे कथयन् अस्ति ग्रन्थकारः। किं कथयति पश्यन्तु, व्याख्यातादौ किं कथयति तत् पश्यामः। कथयति, श्वन् शब्दः प्रायेण राजवत्, नाम यथा राजन् इति शब्दस्य रूपाणि अस्माभिः साधितानि, तद्वत् अस्य श्वन् शब्दस्यापि रूपाणि भवन्ति, एवं किल? कथयति, शसादावचि, आं तर्हि राजवत् चेत् कथं तर्हि रूपाणि? श्वा, श्वानौ, श्वानः, एवं खलु? तदनन्तरं तत्र श्वानं, श्वानौ, एवं रीत्या सुटिपरतः रूपाणि भवन्ति। शसादावचि नाम शस् आदौ येषाम् अथवा यस्य विभक्तिसमूहस्य, तत्र तु कथयति, श्वयुव इति सम्प्रसारणः वकारस्य उकारः। नाम श्वयुव मघोनाम तद्धिते इत्यनेन श्वन् इति शब्दे यः वकारः वर्तते, तस्य वकारस्य स्थाने उकारः इति सम्प्रसारणवर्णः भवति इति भावः। का स्थितिः जायते? श उ अन्, शु अन्, तदेव कथयति अग्रे व्याख्याता, शु अन् इति स्थिते सम्प्रसारणाच्च इति पूर्वरूपम्
इति मत्वा नाम सम्प्रसारणात् चैतन्येन पूर्वरूपं भवति। उकार अकारयोः उ इत्येव भवति, अतः शु न शुन् इति भवति। ततः शस् प्रत्ययः भवति, तस्य अस् इति अवशिष्यते। शुन् अस् शुनस् सस्य ऋत्वविसर्गे सति शुनः इति प्रयोगः तत्र सिद्धः भवति द्वितीया विभक्तेः बहुवचने। समीचीनम्। अग्रे कथयति शुनेति अस्ति अग्रे, अर्थात् शुना इति, अर्थात् तृतीया विभक्तेः एकवचनम् इदं भवति। तर्हि अत्र तदेव नाम सम्प्रसारणं भवति, पूर्वरूपं भवति, ततः टा प्रत्ययः भवति, शुन् आ शुना इति तत्र लभ्यते। इत्यादि इति नाम इत्यादीनि अन्यानि रूपाणि अपि अत्र भवन्ति इति भावः। तर्हि तृतीया द्विवचने श्वभ्यां, बहुवचने तत्र श्वभिः, चतुर्थी विभक्तेः एकवचनस्य रूपं व्याख्यात्रा प्रदत्तं शुने, द्विवचनं श्वभ्यां, बहुवचनं तत्र श्वभ्यः इति। पञ्चमी विभक्तेः एकवचने शुनः इति रूपं दत्तमस्ति, शुनः श्वभ्यां श्वभ्यं। षष्ठी विभक्तेः एकवचने अपि इदं रूपं समानमेव, शुनः श्वभ्यां, नैव द्विवचने शुनोः इति दत्तमस्ति, शुनोः शुनाम्। सप्तमी विभक्तेः एकवचने शुनि, एवं खलु, द्विवचने शुनोः, बहुवचने तत्र श्वसु इति बहुवचने तत्र विशेषः अवगन्तव्यः, श्वसु अर्थात् तदेव भत्वं यस्मिन् यदा लभ्यते अजादिविभक्तौ परतः तत्रैव परिवर्तनम्, अन्यथा राजशब्दवदेव रूपाणि भवन्ति इति भावः। समीचीनम्। कथयति युवन् शब्दोऽपि प्रायेण राजवत्, एवं खलु, युवा युवानौ युवानः, युवा युवानम्, एवं सुटिपरतः तु तत्र परिवर्तनं नास्ति। बहुवचने कश्चन विशेषः वर्तते, नाम द्वितीया विभक्तेः बहुवचने अथवा तत्र यत्र यत्र भसंज्ञायै अवसरः वर्तते तत्र तत्र कश्चन विशेषः अग्रे उच्यमानः वर्तते, स च विशेषः अस्माभिः पठनीयः वर्तते। आम्, तर्हि सुटिपरतः रूपाणि साधितानि सम्बोधनप्रथमायामपि हे युवन्, हे युवानौ, हे युवानः इत्येवं रीत्या रूपाणि भविष्यन्ति। एवं खलु। अतः तत्र कथयति अग्रे शसादावचि विशेषमाः युवन् शब्द इति मूले पश्यन्तु। युवन् शब्दे वस्य उत्वे कृते, अर्थात् युवन् अस्, अस् अर्थात् शस् इत्यस्य अस् इति अवशिष्यते यः सः, युवन् अस् इत्यादि स्थिते श्वयुवमघोः नाम तद्धिते इति कथयति अग्रे। इति वकारस्य सम्प्रसारणे उकारे, नाम तत्र वकारः यः वर्तते सम्प्रसारणसंज्ञकः तस्य उकारे यु उ अन् इति स्थिते सम्प्रसारणाच्चेति पूर्वरूपे, नाम द्वयोः उकारयोः स्थाने एकः एव उकारः तत्र भवति, यु उ न इति स्थिते सवर्णदीर्घे, नाम सवर्णदीर्घः तत्र भवति यू न, सवर्णदीर्घे यून इत्यादिषु इत्यादिरूपेषु सिद्धेषु यूनः, यूना, यूने, यूनः, यूनि, एवमेव सर्वत्रापि एषा एव स्थितिः लप्स्यते सम्प्रसारणानन्तरं। नाम सवर्णदीर्घेन, नाम द्वयोः उकारयोः स्थाने सवर्णदीर्घः तत्र भवति। एवं खलु।
कथयति इत्यादिरूपेषु सिद्धेषु, नाम सिद्धानि यानि रूपाणि सन्ति, यकारस्यापि सम्प्रसारणे प्राप्ते, नाम युवन् शब्दस्य प्रथमः यः यकारः वर्तते तस्यापि सम्प्रसारणमत्र प्राप्नोति इति भावः। एवं खलु। यदि प्रकृते यकारस्यापि सम्प्रसारणं स्यात् तर्हि तत्र क्लेशः स्यात्। यकारस्य वस्तुतः सम्प्रसारणवर्णः कः स्यात् तर्हि? एतेनैव केन? श्वयुवमघो नाम तद्धिते। यकारस्य स्थाने कः सम्प्रसारणवर्णः स्यात्? इकारः। इग्यणः सम्प्रसारणम् इति न्यायेन। तथा च तत्र यूनः इति रूपं न भविष्यति। यकारस्य इकारादेशः इ ऊनः, तदनन्तरं पुनः अस्य इकारस्य यण भवेत् वा? इकारः यः वर्तते, यतः नैव इ ऊनः इति खलु सत्यम्। इ इत्यस्य सम्प्रसारणं यूनः इत्यत्र य इत्यस्य सम्प्रसारणे इकारे का स्थितिः जायते? इ ऊन। ततः सम्प्रसारणाच्च, अर्थात् परतः यः ऊकारः वर्तते सः पूर्वरूपं गृहीष्यति वा न वा? इ नः इनः इति रूपं भविष्यति। द्वितीया बहुवचने, तृतीया एकवचने इना, चतुर्थ्याम् इने, पंचम्याम् इनः, षष्ठ्याम् इनः, सप्तम्याम् इनि। एवं रीत्या अनिष्टानि रूपाणि अत्र लप्स्यन्ते। यतोहि युवन् शब्दे तादृशवर्णद्वयं वर्तते यस्य वर्णद्वयस्य स्थाने सम्प्रसारणं भवितुमर्हति। इक् यणः, अर्थात् यणः इक् सम्प्रसारणं। यणद्वयम् अत्र वर्तते। एकः यण युवन् इत्यत्र यः वकारः सः, अपरः च यण आरम्भे विद्यमानः यकारः एव। समीचीनम्। अतः प्रकृते अनिष्टता स्यात् इति। तर्हि किं कर्तव्यं? तर्हि तत्र कश्चन निषेधः आरब्धव्यः वर्तते। स च निषेधः अग्रे आरप्स्यते। ततः पूर्वं मूले या पङ्क्तिः उक्ता, युवन् शब्दे वस्य उत्वे कृते, नाम वस्य उत्वे कृते, तदनन्तरं तत्र तदेव सवर्णदीर्घादिकं सम्प्रसारणाच्यत्यनेन पूर्वरूपं भवति। सम्प्रसारण तत्र पूर्वरूपानन्तरं तत्र उकारः एव लभ्यते। पुनः सवर्णदीर्घे सति यूनः इत्यादीनि रूपाणि तत्र लभ्यन्ते इति खलु अस्माभिः अधुनैव पठितं। परन्तु पुनः यत् सम्प्रसारणं प्राप्यमाणं वर्तते तस्य तु निवारणं कथञ्चित् कर्तव्यमेव खलु। अतः तत्र कथयति, ततः पूर्वं द्वित्रान् विषयान् इतोपि कथयति। लक्ष्ये लक्षणस्य सकृदेव प्रवृत्तिः इत्यस्य तु नायं विषयः। एकः न्यायः तत्र इतोपि वर्तते खलु, यत् लक्ष्ये लक्षणस्य सकृदेव, नाम एकवारमेव प्रवृत्तिः भवति इति, वा न वा? कथयति इत्यस्य तु अयं विषयः नास्ति। इत्यस्य तु अयं न विषयः। कुतः? लक्ष्यमेकम् अस्ति, अङ्गीकुर्मः। कथयति कार्याश्रयवर्णभेदेन लक्ष्यभेदात्, नाम समग्रम् उदाहरणमेकम् अस्ति, अङ्गीकुर्मः। परन्तु कार्यं कर्तुम् आश्रयरूपः यः वर्णः भवति सः भिन्नः वर्तते।
पूर्वं वकारः इति वर्णः आसीत्, तस्य स्थाने उ इति सम्प्रसारणं कृतम्। अधुना यकारः इति वर्णः अस्ति, तस्य स्थाने सम्प्रसारणस्य विषये चर्चा क्रियमाणा वर्तते। अतः समानमेव लक्ष्यम् इति न मन्तव्यम्, लक्ष्यमपि भिन्नमेव अत्र वर्तते। उदाहरणम् एकं वर्तते, तदङ्गीकुर्मः, परन्तु एकस्मिन्नेव उदाहरणे भिन्नभिन्नवर्णमादाय भिन्नभिन्नकार्यं भवितुम् अर्हत्येव खलु, अथवा एकमेव कार्यं भिन्नभिन्नवर्णे भवितुम् अर्हत्येव खलु। ततः लक्ष्यभेदोऽपि भवत्येव। वा न वा? तदेव कथयति लक्ष्ये लक्षणस्य सकृदेव प्रवृत्तिः इत्यस्य तु अयं विषयः न कार्याश्रयवर्णभेदेन। कार्यं कर्तुम् आश्रयः यस्य वर्णस्य स्वीक्रियमाणः वर्तते स तु भिन्नः खलु इति भावः। लक्ष्यभेदात् नाम लक्ष्यभेदः भवति। कथयति अन्यथा संस्कर्ता इत्यादौ, पूर्वमस्माभिः संस्कृता इत्यत्र 800 रूपाणि साधितानि इति भवन्तः स्मरेयुः, एवं खलु। संस्कर्ता इत्यादौ अनचि च इत्यादेः असकृत्प्रवृत्त्यनुपपत्तेरिति भावः। तत्र अस्माभिः असकृत् नाम एकवारं न, असकृत् तत्र अनचि च इत्यस्य प्रवृत्तिः कृता, प्रदर्शिता। आम्, तत्र एकं वर्णमेव आदाय अनचि च इति पुनः पुनः प्रवर्तते स्म यदि, तर्हि आरोपणं कर्तुं शक्यते स्म यत् लक्ष्ये लक्षणं सकृदेव। परन्तु तत्र कदाचित् सकारस्य द्वित्वं कुर्मः, कदाचित् ककारस्य कुर्मः, कदाचित् कस्य कुर्मः, कदाचित् कस्य कुर्मः, कदाचित् अन्यस्य कुर्मः, एवं खलु। अतः एकमेव लक्ष्यं यदि वर्तते, नाम एकः एव वर्णः यदि वर्तते, तत्रैव वर्णे एकं कार्यं सकृत्प्रवृत्तं, पुनः तत्र तद्वर्णमादाय एव पुनः तत्र तदेव कार्यं तत्र अस्माभिः यदि क्रियमाणं वर्तते, तदा तस्य निषेधः प्रवर्तते एतेन वचनेन। केन? लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति। परन्तु संस्कृता इत्यादिषु यथा तद्वद् अत्रापि तत्र लक्ष्यभेदः वर्तते। वकारस्य एव पुनः सम्प्रसारणं यदि प्राप्नोति स्म, तदा लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति वक्तुं शक्नुमः स्म। परन्तु वकारस्य तु सम्प्रसारणं जातम्, इदानीं यकारः वर्तते, तस्य अधुना सम्प्रसारणस्य विषयः अत्र उच्यमानः वर्तते। एवं खलु। तर्हि किं कर्तव्यं? तर्हि तदेव अनिष्टता भविष्यति। यदि यकारस्यापि सम्प्रसारणमत्र प्रवृत्तं, तर्हि नूनमेव अनिष्टं रूपम् अस्माकं पुरतः अत्र उपलप्स्यते इति भावः। तर्हि वचनं तादृशं कर्तव्यं येन वचनेन अत्र अनपेक्षितस्य सम्प्रसारणस्य निवृत्तिः स्यात् इति। तर्हि किं तद्वचनम् इत्यदग्रिमं सूत्रम् अवधानेन च पठनीयं, यतोहि तस्य सूत्रस्य अग्रिमेषु प्रकरणेषु महती अपेक्षा तत्र भविष्यति। यद्यपि इदं सूत्रं तत्र अचः परस्मिन् पूर्वविधौ इत्यत्र अल्विध्यर्थम् अल्विधावपि स्थानिवद्भावः भवति इति तस्य वव्रश्च इत्यत्र रूपसाधनवेलायाम् अर्थात् वव्रश्च इति प्रयोजनप्रदर्शनवेलायाम् अस्माभिः अस्य चर्चा कृता आसीत्। परन्तु तत्र तु आनुषङ्गिकतया, तत्र प्रधानः विषयः तु भिन्नः एव भवति वस्तुतः बोधनाय। यद्यपि अस्यापि तत्र सम्बन्धः अगाधतया अस्त्येव, तथापि क्रमानुरोधेन तु अथवा आवश्यकतानुरोधेन तु तत्सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते, सूत्रं वर्तते एव।
पश्यन्तु, चतुर्थाध्याये एव अस्माभिः श्वयो मघो नाम तद्धिते इति पठितं 33-शततमं सूत्रं। परन्तु इदं सूत्रं तु क्षन्तव्यः षष्ठाध्याये, श्वयो मघो नाम तद्धिते षष्ठाध्याये चतुर्थे पादे, इदं तु प्रथमे एव पादे वर्तते। तत्रापि 37तमं सूत्रं भवति। सूत्रं वर्तते न सम्प्रसारणे सम्प्रसारणम् इति। एवं किल सम्प्रसारणे परतः सम्प्रसारणं न भवति इति सूत्रस्य पदानि दृष्ट्वा सामान्यतया अर्थः अत्र भासमानः वर्तते। किम् एवमेव अर्थः वर्तते वा पश्यामः। आदौ पदपरिचयं प्राप्नुमः। प्रकृते तत्र न इति प्रथमं पदं यद् भवति तद् अव्ययपदं भवति। सम्प्रसारणे इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्प्रसारणम् इति च प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। प्रकृते सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। किमपि गतसूत्रात् तत्र स्वीकर्तव्यमिति नास्ति। मूले पश्यन्तु, सूत्रार्थः कृतः सम्प्रसारणे परतः, अर्थात् सम्प्रसारणे इत्यत्र या सप्तमी विभक्तिः वर्तते सा सप्तमी विभक्तिः निमित्तसप्तमी भवति। सम्प्रसारणे परतः पूर्वस्य यणः सम्प्रसारणं न स्यात्। एवं किल नाम सम्प्रसारणं किं भवति? इक् इति सम्प्रसारणं भवति। नाम यणः स्थाने आगतः यः इक् सः सम्प्रसारणम् इति भवति। इग्यणः सम्प्रसारणम् इति नियमात्। तर्हि प्रकृते यदि तादृशः इक् वर्णः परतः सम्प्रसारणतया लब्धः वर्तते, तादृशे सम्प्रसारणवर्णे परतः पूर्वं यदि कस्यचित् यणः स्थाने इक् सम्प्रसारणं प्राप्यमाणं वर्तते तर्हि तन्न भवति, तस्य निषेधः उच्यते। सम्प्रसारणे परतः इति अर्थः सम्प्रसारणे इत्यत्र निमित्तसप्तम्याः आश्रयणेन लभ्यते इति भावः। समीचीनम्। ततः अग्रे कथयति सवर्णदीर्घसम्पन्नस्य, नाम ततः पूर्वमुक्तं व्याख्यात्र इति यकारस्येति मूले उक्तं खलु, इति यकारस्य नेत्वं, नाम यूनः इति प्रयोगः साधितः खलु। तत्र यकारः यः अस्ति तस्य इत्वं न भवति, अर्थात् सम्प्रसारणात् श्वयुवमघो नाम तद्धिते इत्यनेन सूत्रेण इकारः तत्र नायाति इति भावः। इकारः सम्प्रसारणवर्णः यः वर्तते सः तत्र नायाति इति भावः। सम्यक् कथयति सम्प्रसारणदीर्घनिष्पन्नस्य, नाम इति यकारस्य नेत्वमिति यद् मूले उक्तं तस्य अर्थं बोधयन्नस्ति व्याख्याता। कथयति सम्प्रसारणदीर्घनिष्पन्नस्य उकारस्य यूनः इति यदस्माभिः साधितं वर्तते तत्र अचः परस्मिन् इति स्थानिवत्वेन सम्प्रसारणतया, नाम तत्र दीर्घत्वेन, पूर्वं यः उकारः परतः च यः उकारः तयोः दीर्घिति एकादेशः जातः खलु। अतः अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात्। परनिमित्तः ऊनिमित्तः अजादेशः अचः स्थाने जातः आदेशः, नाम प्रथम ऊकारस्यापि आदेशः जातः एव वर्तते खलु। स्थानिवत् स्यात् अर्थात् उवत् स्यात्। आदेशः कः? एकादेशः कः? ऊ इति। द्वौ च स्थानिनौ उ उ उ उ
ह्रस्व उकारभूतौ प्रक्रियायां दृष्टौ अस्माभिः। तत्र पूर्ववर्णः यः वर्तते सः सम्प्रसारणसंज्ञकः, यतोहि वकारस्य स्थाने आगतः वर्तते। एवं खलु, तदेव कथयन् अस्ति। अचः परस्मिन् इति स्थानिवत्वेन सम्प्रसारणतया यकारस्य सम्प्रसारणपरकत्वात्। नाम स्थानिवद्भावेन इदानीम् एकादेशः स्थानिवद्भावं प्राप्नोति, अर्थात् सम्प्रसारणवर्णः यः उकारः तस्य धर्मं प्राप्नोति, दीर्घः यः एकादेशः जातः वर्तते। अतः सम्प्रसारणवर्णः परतः लभ्यते। कस्मात्? यकारात् परतः, यून इत्यत्र यकारात् परतः। तदेव कथयन् अस्ति, यकारस्य सम्प्रसारणपरकत्वात् न सम्प्रसारणम् इकारः इत्यर्थः। नाम इकारः इति सम्प्रसारणं न भवति इति। एवं किल। अतः तत्र तु कुतः न सम्प्रसारणे सम्प्रसारणम् इति निषेधस्य प्रवृत्तिः भवति। अतः एवं किल। अग्रे कथयति, केचन विचाराः अत्र वर्तन्ते, तानपि पश्यामः। व्याख्याता कथयन् अस्ति, ननु उकारद्वयस्थानिकस्य, अस्य विमर्शः तु पश्चात् करिष्यते, यद् मूले अग्रे पङ्क्तिः वर्तते का, अत एव ज्ञापकात् अन्त्यस्य यणः पूर्वं सम्प्रसारणम् इति इदं तु अस्माभिः पश्चात् पठिष्यते। परन्तु ततः पूर्वं केचन, नाम सद्यः विचारः अस्माभिः यः पठितः, न सम्प्रसारणे सम्प्रसारणम् इति पुरस्कृत्य यकारस्य सम्प्रसारणात् अनिष्टता न भवति इति यद् अधुना अस्माभिः सद्य एव तत्र प्रवर्तितं, तत्सम्बद्धान् एव कांश्चन विचारान् अग्रे कथयन् अस्ति। तदेव अस्माभिः द्रष्टव्यं वर्तते। कथयति, ननु उकारद्वयस्थानिकस्य ऊकारस्य, यून अस् इत्यत्र, यून इत्यत्र नाम उ उ, य उ उ, एवं किल। य उ उ इत्यवस्थायां तत्र दीर्घः खलु कृतः, युवन् इति आसीत् खलु। यु वन्, वकारस्य उकारादेशः, यु उ अन्, उकार अकारयोः तु पूर्वरूपं प्रवृत्तम्, अर्थात् उकारस्य अकारस्य तु उ इति आगतः। तदनन्तरं यु उन्, अर्थात् यु इत्यस्य यः उकारः, उन् इत्यस्य च यः उकारः, तयोः सवर्णदीर्घः तदनन्तरम् अस्माभिः प्रवर्तितः खलु, तत्र उच्यमानं वर्तते। एवं किल। ननु उकारद्वयस्थानिकस्य ऊकारस्य, उकारद्वयस्थानी यः ऊकारः वर्तते तस्य स्थानिवत्वे सति, स्थानिवद्भावे सति तस्य उकारद्वयात्मकतया, स्थानिवद्भावेन तत्र उकारद्वयं लभ्यते खलु। यथा उकारद्वयस्थानिकः एषः दीर्घ ऊकारः वर्तते, द्वयोः दीर्घयोः ऊकारयोः स्थाने एषः दीर्घः ऊकारः जातः वर्तते। कथयति, स्थानिवत्वे सति तस्य उकारद्वयात्मकतया, नाम सः इदानीं परतः एकः एव उकारः न भवति, उकारद्वयं भवति। एतद् द्वौ स्थानिनौ एकादेशे कर्तव्ये भवतः। एकादेशः तत्रैव भवति यत्र स्थानिद्वयं भवति, एकस्य स्थानिनः स्थाने एकादेशः असम्भवात् न भवति। सः तु केवलः आदेशः, न तु एकादेशः। कथयति, उकारद्वयात्मकतया प्रथमेन उकारेण व्यवधानात्, नाम प्रथमः उकारः तत्र व्यवधानभूतः भवति मध्ये, स्थानिवद्भावेन यत् उकारद्वयं लब्धं वर्तते। सम्प्रसारणपरत्वाभावात्, नाम परतः सम्प्रसारणवर्णः एव न लभ्यते। एवं खलु, परतः तु उकारः वर्तते, मध्ये अपरेण उकारेण, प्रथम उकारेण व्यवधानकारणात्। कथमिह निषेधः,
नाम अत्र निषेधः कथं स्यात् इति आक्षिप्यते। सम्यक्। एतम् आक्षेपं वयं बुद्धौ दृढीकुर्मः। अस्य समाधानम् अग्रिमे पाठे भविष्यति। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 25तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।